कलियुगे कलिप्रथमचरणे भूर्लोके जम्बुद्वीपे भरतखण्डे भारतवर्षे भारतराष्ट्रान्तर्गतस्मिन् सहितमन्ता जीवनाम्बिकानां देव्या सहित टङ्कप्रसाद रेणुका देवी सहित अम्बिका यमुनाथ सदुर्गा देवी बालकृष्ण रीतानां देव्या सहित हरिप्रसाद तुकारां देव्या नमो नमस्ते कलशे वरुणादिदेवताभ्यो नमः प्रार्थना पूर्वकम् अनन्तकोटि नमस्कारान् समर्पयामि ततो गणपतिं ध्यायेत् ओम गणानां त्वा गणपतिग्नो हवामहे प्रियाणां त्वा प्रियपतिग्नो हवामहे निधीनां त्वा निधिपतिग्नो हवामहे वसो मम अहमजानि गर्भधमात्मजासि गर्भधम् सिद्धिबुद्धिसहिताय विघ्नार्त्रे श्रीमन्महागणाधिपतये नमः ध्यायामि नमो नमस्ते विघ्नार्त्रे श्रीमन्महागणाधिपतये नमः प्रार्थना पूर्वकम् अनंतकोटि नमस्कारान् समर्पयामि गणपति गजानन भगवान को देवता पार्वाण गुणेन मकाटन्वन्तां पशुवने पशुदे समेन्दु ददा महाकाली महालक्ष्मी महासरस्वती सहि स्वरूपिण्ये त्रिगुणात्मिकाय पराम्बिकाय जगज्जनन्ये भगवते दुर्गा देव्यै नमः ध्यायामि सर्वोपचारार्थिगन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सदा नमोस्तुते प्रार्थना पूर्वकम् अनन्तकोटि नमस्कारान् च समर्पयामि पूजितो लक्ष्मीनारायणस्य ध्यानं कुर्यात् ओम इदं विष्णुर्विचक्रमेत्रे धारिदधे पदं समूढमस्य पाग्मुसुरे स्वाहा श्रीस्तते लक्ष्मी सर्वज्ञा बहुरात्रे पार्श्वे नक्षत्राणि रूपमस्मि नव्यात्तं विष्णुर्निघाना मुम्बई घान सर्वलोकं मयि घान भगवद्भ्यां लक्ष्मीनारायणाभ्यां नमः ध्यायामि ध्यानपुष्पं समर्पयामि भूपामृतस्य देवीं वर्तमानं स्वेदमे सनभिते वसुधवे समिधाग्निन्दुवस्यादभेते बोधयतादिधिम् अस्मिन् हव्याजुहोदना सुसमित्ताय शोचिधे एतान्ति प्रणातीर्जन्तु हत्याता दुःखसुवासामि धो मम भूर्भुवः स्वस्यो त्वमग्ने भद्रं करिष्यते भवेत्तच्चमङ्गिरः उपत्वाग्ने विवेति वेदोषावस्तर्धिया भयं नमो भरन्त एवसे राजन्नमध्वराणां भूपामृतस्य देवीं वर्तमानं स्वेदमे सनभिते वसूनवे सोपायनो भव सजस्वान स्वस्तये Krishna, Nandanaaya Bhagavan
भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय। वासुदेव भगवान को आरती सल्काइदिनु होला। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यतो दैत्यवधार्थाय देवानां पालनाय च तस्मै देवाय सत्याय सगुणाय महात्मने व्यक्ताव्यक्तस्वरूपाय ऋषिकपतये नमः। गृहाणार्थ मया दत्तं रमया सहित प्रभु उमया सहित एवं व्याप्त्वा महादेवी यथा योग्यं तथा सुतासुरैः पूर्वमवेष्टसंश्रया तथा सुरेन्द्रेण जिनेन्द्रसेविता करोरुषाणः शुभहेतुरेश्वरी शुभानि भद्राण्यभिहन्तु चापदा रोगानधेषा नपांसि रुष्टा रुष्टा कामान् सकलान् वेष्टान् त्वामाश्रितानां न विपन्नराणां त्वामानन्दे शरणागतदीनाथ परित्राणपरायणे सर्वस्यापि हरे देवी निर्भयाः पुत्राः सन्तो पुत्रिणः सन्तो पौत्रिणः नदां सदा सन्तो देवं दुसलां सदा स्वस्ति प्रदाभ्यः